श्री आनंद रामायण महात्म्य रम्यं पवित्रमानन्ददायकं च मनोहरम् आनन्दसंज्ञकं रामचरितं पुण्यवर्धनम् रामायणमिदं येत्र भक्त्या शृण्वन्ति मानवाः पुत्रः पौत्रः सुहृद्भिश्च न वियोगं लभन्ति ते एतत् प्रातः समुत्थाय आनन्दरामायणं शुभम् ये पठन्ति नरा भक्त्या ते सुखं प्राप्नुवन्ति हि काण्डं सर्गोऽथा श्लोकस्त्वानन्दाख्यस्य प्रत्यहं न नराः कीर्तयंस्तत्र तेषां जन्मनिरर्थकम् आनन्दरामायणमेतदुत्तमं ये रामदासस्य सुखे मुखेन कीर्तितम् श्रीराघवेण जनाघनासनं नानाचरित्रैर्वरकौतुकैर्युतं धन्यः स वाल्मीकिमुनिः कपीश्वरो रामायणं वै शतकोटिसम्मितं कृतं पुरा येन सविस्तरं शुभं यस्माश्च सारं कथितं मया तव आनन्दरामायणमेतदुत्तमं श्रीजानकीक्रीडनकौतुकैर्युतं शृण्वन्ति गायन्ति वदन्ति वा परान् कुर्वन्ति पारायणमादराश्च यो लभन्ति पुत्रानतिबुद्धिमत्तरान् स्त्रीश्चापि पौत्रान् परमान् महो मनोहरान् धनानि धान्यानि पशूश्च मानवाः श्रीरामचन्द्रस्य पदं प्रियान्ति ते आनन्दसंज्ञं पठश्च नित्यं श्रोतुश्च भक्त्या लिखितुश्च रामः अतिप्रसन्नश्च सदा समीपे सीता समेतः श्रियमातनोति आनन्दरामायणजाह्वनीयं पापापहन्त्री मलिनस्य जन्तोः आनन्दरामायणकामधेनुस्त्वियं जनानामतिकामदोग्री रामायणं जनमनोहरमादिकाव्यं ब्रह्मादिभिः सुरवरैरपि संस्तुतं च श्रद्धान्वितः पठति वै शृणुयात् स नित्यं विष्णोः प्रियाति सदनं सविशुद्धदेहः आनन्दरामायणमादरेण श्रीरामचन्द्रेण मुनेर्मुखेन तद्रामदासस्य मुदेव चोक्तं भक्तिप्रदं मुक्तिदमेतदत्र आनन्दरामायणमादरेण शृणोति वा श्रावयते च भक्त्या सस्वीयकामानखिलान् वाप्य वैकुण्ठलोकं खलु गच्छति स्वेः आनन्दरामायणतोऽधिकानि न सन्ति तीर्थानि हरेस्थलानि क्षेत्राणि धान्यानि पुण्यदानि तथा पुराणान्यथ कीर्तनानि आनन्दरामायणमेतदुत्तमं जप्यं पवित्रं श्रवणीयमादरात् यन्मङ्गलानामपि मङ्गलप्रदं स्मरानित्यं प्रणमामि सादरम्। एक श्लोकी आनन्दरामायणम् आदौ रावण मर्दनं द्विजगिरातीर्थाटनं सीतया साकेते दशवाजिमेधकरणं पत्न्या विलासाटनं स्त्रीपुत्रग्रहणं स्नुखार्थमटनं पृथिव्याश्च संरक्षणम् रामार्चादिनिरूपणं दयतया स्वीयस्थलारोहणम् इति श्री एकश्लोकी आनन्दरामायणं सम्पूर्णम्। ॐ श्री आनन्दरामायण महात्म्य रम्यं पवित्रमानन्ददायकं च मनोहरम् आनन्दसंज्ञकं रामचरितं पुण्यवर्धनम् रामायणमिदं येत्र भक्त्या शृण्वन्ति मानवाः पुत्रः पौत्रः सुहृद्भिश्च न वियोगं लभन्ति ते एतत् प्रातः समुत्थाय आनन्दरामायणं शुभम्
ये पठन्ति नरा भक्त्या ते सुखं प्राप्नुवन्ति हि। काण्डं सर्गोऽथा श्लोकस्त्वानन्दाख्यस्य प्रत्यहं न नराः कीर्तयंस्तत्र तेषां जन्मनिरर्थकम्। आनन्दरामायणमेतदुत्तमं ये रामदासस्य सुखे मुखेन कीर्तितं। श्रीराघवेण जनाघनासनं नानाचरित्रैर्वरकौतुकैर्युतं। धन्यः स वाल्मीकिमुनिः कपीश्वरो रामायणं वै शतकोटिसम्मितं कृतं पुरा येन सविस्तरं शुभं यस्माश्च सारं कथितं मया तव। आनन्दरामायणमेतदुत्तमं श्रीजानकीक्रीडनकौतुकैर्युतं। शृण्वन्ति गायन्ति वदन्ति वा परान् कुर्वन्ति पारायणमादराश्च यो। लभन्ति पुत्रानतिबुद्धिमत्तरान् स्त्रीश्चापि पौत्रान् परमान् महो मनोहरान्। धनानि धान्यानि पशूश्च मानवाः श्रीरामचन्द्रस्य पदं प्रियान्ति ते। आनन्दसंगं पठश्च नित्यं श्रोतुश्च भक्त्या लिखितुश्च रामः। अतिप्रसन्नश्च सदा समीपे सीता समेतः श्रियमातनोति। आनन्दरामायणजाह्वनीयं पापापहन्त्री मलिनस्य जन्तोः। आनन्दरामायणकामधेनुस्त्रियं जनानामतिकामदोग्री। रामायणं जनमनोहरमादिकाव्यं ब्रह्मादिभिः सुरवरैरपि संस्तुतं च। श्रद्धान्वितः पठति वै शृणुयात् स नित्यं विष्णोः प्रियाति सदनं सविशुद्धदेहः। आनन्दरामायणमादरेण श्रीरामचन्द्रेण मुनेर्मुखेन तद्रामदासस्य मुदेव चोक्तं भक्तिप्रदं मुक्तिदमेतदत्र। आनन्दरामायणमादरेण शृणोति वा श्रावयते च भक्त्या स स्वीयकामानखिलान् वाप्य वैकुण्ठलोकं खलु गच्छति स्वेः। आनन्दरामायणतोऽधिकानि न सन्ति तीर्थानि हरेस्थलानि। क्षेत्राणि धान्यानि पुण्यदानि तथा पुराणान्यथ कीर्तनानि। आनन्दरामायणमेतदुत्तमं जप्यं पवित्रं श्रवणीयमादरात्। यन्मङ्गलानामपि मङ्गलप्रदं स्मरामि नित्यं प्रणमामि सादरम्। एक श्लोकी आनन्दरामायणम्। आदौ रावण मर्दनं द्विजगिरातीर्थाटनं सीतया साकेते दशवाजिमेधकरणं पत्न्या विलासाटनं स्त्रीपुत्रग्रहणं स्नुखार्थमटनं पृथिव्याश्च संरक्षणम्। रामार्चादिनिरूपणं दयतया स्वीयस्थलारोहणम्। इति श्री एकश्लोके आनन्दरामायणं सम्पूर्णम्। ॐ श्री आनन्दरामायण महात्म्य रम्यं पवित्रमानन्ददायकं च मनोहरम् आनन्दसंज्ञकं रामचरितं पुण्यवर्धनम्। रामायणमिदं येऽत्र भक्त्या शृण्वन्ति मानवाः पुत्रः पौत्रः सुहृद्भिश्च न वियोगं लभन्ति ते। एतत् प्रातः समुत्थाय आनन्दरामायणं शुभं ये पठन्ति नरा भक्त्या ते सुखं प्राप्नुवन्ति हि। काण्डं सर्गोऽथा श्लोकस्त्वानन्दाख्यस्य प्रत्यहं न नराः कीर्तयंस्तत्र तेषां जन्मनिरर्थकम्। आनन्दरामायणमेतदुत्तमं ये रामदासस्य सुखे मुखेन कीर्तितं।
श्रीराघवेण जनाघनासनं नानाचरित्रैर्वरकौतुकैर्युतं धन्यः स वाल्मीकिमुनिः कपीश्वरो रामायणं वै शतकोटिसम्मितं कृतं पुरा येन सविस्तरं शुभं यस्माश्च सारं कथितं मया तव आनन्दरामायणमेतदुत्तमं श्रीजानकीक्रीडनकौतुकैर्युतं शृण्वन्ति गायन्ति वदन्ति वा परान् कुर्वन्ति पारायणमादराश्च यो लभन्ति पुत्रानतिबुद्धिमत्तरान् स्त्रीश्चापि पौत्रान् परमान् महो मनोहरान् धनानि धान्यानि पशूश्च मानवाः श्रीरामचन्द्रस्य पदं प्रियान्ति ते आनन्दसंगं पठश्च नित्यं श्रोतुश्च भक्त्या लिखितुश्च रामः अतिप्रसन्नश्च सदा समीपे सीता समेतः श्रियमातनोति आनन्दरामायणजावनीयं पापापहन्त्री मलिनस्य जन्तोः आनन्दरामायणकामधेनुस्त्वियं जनानामतिकामदोग्री रामायणं जनमनोहरमादिकाव्यं ब्रह्मादिभिः सुरवरैरपि संस्तुतं च श्रद्धान्वितः पठति वै शृणुयात् स नित्यं विष्णोः प्रियाति सदनं सविशुद्धदेहः आनन्दरामायणमादरेण श्रीरामचन्द्रेण मुनेर्मुखेन तद्रामदासस्य मुदेव चोक्तं भक्तिप्रदं मुक्तिदमेतदत्र आनन्दरामायणमादरेण शृणोति वा श्रावयते च भक्त्या सस्वीयकामानखिलान् वाप्य वैकुण्ठलोकं खलु गच्छति स्वेः आनन्दरामायणतोऽधिकानि न सन्ति तीर्थानि हरेस्थलानि क्षेत्राणि धान्यानि पुण्यदानि तथा पुराणान्यथ कीर्तनानि आनन्दरामायणमेतदुत्तमं जप्यं पवित्रं श्रवणीयमादरात् यन्मङ्गलानामपि मङ्गलप्रदं स्मृतिं प्रणमामि सादरम्। एक श्लोकी आनन्दरामायणम्। आदौ रावण मर्दनं द्विजगिरातीर्थाटनं सीतया साकेते दशवाजिमेधकरणं पत्न्या विलासाटनं स्त्रीपुत्रग्रहणं स्नुखार्थमटनं पृथिव्याश्च संरक्षणम् रामार्चादिनिरूपणं दयतया स्वीयस्थलारोहणम् इति श्री एकश्लोके आनन्दरामायणं सम्पूर्णम्। ॐ श्री आनन्दरामायण महात्म्य रम्यं पवित्रमानन्ददायकं च मनोहरम् आनन्दसंज्ञकं रामचरितं पुण्यवर्धनं रामायणमिदं यत्र भक्त्या शृण्वन्ति मानवाः पुत्रः पौत्रः सुहृद्भिश्च न वियोगं लभन्ति ते एतत् प्रातः समुत्थाय आनन्दरामायणं शुभं ये पठन्ति नरा भक्त्या ते सुखं प्राप्नुवन्ति हि काण्डं सर्गोऽथा श्लोकस्त्वानन्दाख्यस्य प्रत्यहं न नराः कीर्तयंस्तत्र तेषां जन्म निरर्थकम् आनन्दरामायणमेतदुत्तमं ये रामदासस्य सुखे मुखेन कीर्तितं श्रीराघवेण जनाघनासनं नानाचरित्रैर्वरकौतुकैर्युतं धन्यः स वाल्मीकिमुनिः कपीश्वरो रामायणं वै शतकोटिसम्मितं कृतं पुरा येन सविस्तरं शुभं यस्माश्च सारं कथितं मया तव
आनन्दरामायणमेतदुत्तमं श्रीजानकीक्रीडनकौतुकैर्युतं शृण्वन्ति गायन्ति वदन्ति वा परान् कुर्वन्ति पारायणमादराश्च यो लभन्ति पुत्रानतिबुद्धिमत्तरान् स्त्रीश्चापि पौत्रान् परमान् महो मनोहरान् धनानि धान्यानि पशूश्च मानवाः श्रीरामचन्द्रस्य पदं प्रियान्ति ते आनन्दसंगं पठश्च नित्यं श्रोतुश्च भक्त्या लिखितुश्च रामः अतिप्रसन्नश्च सदा समीपे सीता समेतः श्रियमातनोति आनन्दरामायणजावनीयं पापापहन्त्री मलिनस्य जन्तोः आनन्दरामायणकामधेनुस्त्रियं जनानामतिकामदोग्री रामायणं जनमनोहरमादिकाव्यं ब्रह्मादिभिः सुरवरैरपि संस्तुतं च श्रद्धान्वितः पठति वै शृणुयात् स नित्यं विष्णोः प्रियाति सदनं सविशुद्धदेहः आनन्दरामायणमादरेण श्रीरामचन्द्रेण मुनेर्मुखेन तद्रामदासस्य मुदेव चोक्तं भक्तिप्रदं मुक्तिदमेतदत्र आनन्दरामायणमादरेण शृणोति वा श्रावयते च भक्त्या सस्वीयकामानखिलान् वाप्य वैकुण्ठलोकं खलु गच्छति स्वेः आनन्दरामायणतोऽधिकानि न सन्ति तीर्थानि हरेस्थलानि क्षेत्राणि धान्यानि पुण्यदानि तथा पुराणान्यथ कीर्तनानि आनन्दरामायणमेतदुत्तमं जप्यं पवित्रं श्रवणीयमादरात् यन्मङ्गलानामपि मङ्गलप्रदं स्मरामि नित्यं प्रणमामि सादरम्। एक श्लोकी आनन्दरामायणम् आदौ रावण मर्दनं द्विजगिरातीर्थाटनं सीतया साकेते दशवाजिमेधकरणं पत्न्या विलासाटनं स्त्रीपुत्रग्रहणं स्नुखार्थमटनं पृथिव्याश्च संरक्षणम् रामार्चादिनिरूपणं दयतया स्वीयस्थलारोहणम् इति श्री एकश्लोकी आनन्दरामायणं सम्पूर्णम्। ॐ श्री आनन्दरामायण महात्म्य रम्यं पवित्रमानन्ददायकं च मनोहरम् आनन्दसंगकं रामचरितं पुण्यवर्धनं रामायणमिदं यत्र भक्त्या शृण्वन्ति मानवाः पुत्रः पौत्रः सुहृद्भिश्च न वियोगं लभन्ति ते एतत् प्रातः समुत्थाय आनन्दरामायणं शुभं ये पठन्ति नरा भक्त्या ते सुखं प्राप्नुवन्ति हि काण्डं सर्गोऽथा श्लोकस्त्वानन्दाख्यस्य प्रत्यहं न नराः कीर्तयंस्तत्र तेषां जन्मनिरर्थकम् आनन्दरामायणमेतदुत्तमं ये रामदासस्य सुखे मुखेन कीर्तितं श्रीराघवेण जनाघनासनं नानाचरित्रैर्वरकौतुकैर्युतं धन्यः स वाल्मीकिमुनिः कपीश्वरो रामायणं वै शतकोटिसम्मितं कृतं पुरा येन सविस्तरं शुभं यस्माश्च सारं कथितं मया तव आनन्दरामायणमेतदुत्तमं श्रीजानकीक्रीडनकौतुकैर्युतं शृण्वन्ति गायन्ति वदन्ति वा परान् कुर्वन्ति पारायणमादराश्च यो लभन्ति पुत्रानतिबुद्धिमत्तरान् स्त्रीश्चापि पौत्रान् परमान् महो मनोहरान् धनानि धान्यानि पशूश्च मानवाः
श्रीरामचन्द्रस्य पदं प्रियान्ति ते आनन्दसंगं पठश्च नित्यं श्रोतुश्च भक्त्या लिखितुश्च रामः अतिप्रसन्नश्च सदा समीपे सीता समेतः श्रियमातनोति आनन्दरामायणजाह्वनीयं पापापहन्त्री मलिनस्य जन्तोः आनन्दरामायणकामधेनुस्त्रियं जनानामतिकामदोग्री रामायणं जनमनोहरमादिकाव्यं ब्रह्मादिभिः सुरवरैरपि संस्तुतं च श्रद्धान्वितः पठति वै शृणुयात् स नित्यं विष्णोः प्रियाति सदनं सविशुद्धदेहः आनन्दरामायणमादरेण श्रीरामचन्द्रेण मुनेर्मुखेन तद्रामदासस्य मुदेव चोक्तं भक्तिप्रदं मुक्तिदमेतदत्र आनन्दरामायणमादरेण शृणोति वा श्रावयते च भक्त्या स स्वीयकामानखिलान् वाप्य वैकुण्ठलोकं खलु गच्छति स्वेः आनन्दरामायणतोऽधिकानि न सन्ति तीर्थानि हरेस्थलानि क्षेत्राणि धान्यानि पुण्यदानि तथा पुराणान्यथ कीर्तनानि आनन्दरामायणमेतदुत्तमं जप्यं पवित्रं श्रवणीयमादरात् यन्मङ्गलानामपि मङ्गलप्रदं स्मरामि नित्यं प्रणमामि सादरम्। एक श्लोकी आनन्दरामायणम् आदौ रावण मर्दनं द्विजगिरातीर्थाटनं सीतया साकेते दशवाजिमेधकरणं पत्न्या विलासाटनं स्त्रीपुत्रग्रहणं स्नुखार्थमटनं पृथिव्याश्च संरक्षणम् रामार्चादिनिरूपणं दयतया स्वीयस्थलारोहणम् इति श्री एकश्लोके आनन्दरामायणं सम्पूर्णम्। ॐ श्री आनन्दरामायण महात्म्य रम्यं पवित्रमानन्ददायकं च मनोहरम् आनन्दसंज्ञकं रामचरितं पुण्यवर्धनम् रामायणमिदं यत्र भक्त्या शृण्वन्ति मानवाः पुत्रः पौत्रः सुहृद्भिश्च न वियोगं लभन्ति ते एतत् प्रातः समुत्थाय आनन्दरामायणं शुभं ये पठन्ति नरा भक्त्या ते सुखं प्राप्नुवन्ति हि काण्डं सर्गोऽथा श्लोकस्त्वानन्दाख्यस्य प्रत्यहं न नराः कीर्तयंस्तत्र तेषां जन्मनिरर्थकम् आनन्दरामायणमेतदुत्तमं ये रामदासस्य सुखे मुखेन कीर्तितं श्रीराघवेण जनाघनासनं नानाचरित्रैर्वरकौतुकैर्युतं धन्यः स वाल्मीकिमुनिः कपीश्वरो रामायणं वै शतकोटिसम्मितं कृतं पुरा येन सविस्तरं शुभं यस्माश्च सारं कथितं मया तव आनन्दरामायणमेतदुत्तमं श्रीजानकीक्रीडनकौतुकैर्युतं शृण्वन्ति गायन्ति वदन्ति वा परान् कुर्वन्ति पारायणमादराश्च यो लभन्ति पुत्रानतिबुद्धिमत्तरान् स्त्रीश्चापि पौत्रान् परमान् महो मनोहरान् धनानि धान्यानि पशूश्च मानवाः श्रीरामचन्द्रस्य पदं प्रियान्ति ते आनन्दसंगं पठश्च नित्यं श्रोतुश्च भक्त्या लिखितुश्च रामः अतिप्रसन्नश्च सदा समीपे सीता समेतः श्रियमातनोति आनन्दरामायणजाह्वनीयं पापापहन्त्री मलिनस्य जन्तोः
आनन्दरामायण कामधेनुस्त्वियं जनानामतिकामदोग्री रामायणं जनमनोहरमादिकाव्यं ब्रह्मादिभिः सुरवरैरपि संस्तुतं च श्रद्धान्वितः पठति वै शृणुयात् स नित्यं विष्णोः प्रियाति सदनं सविशुद्धदेहः आनन्दरामायणमादरेण श्रीरामचन्द्रेण मुनेर्मुखेन तद्रामदासस्य मुदेव चोक्तं भक्तिप्रदं मुक्तिदमेतदत्र आनन्दरामायणमादरेण शृणोति वा श्रावयते च भक्त्या सस्वीयकामानखिलान् वाप्य वैकुण्ठलोकं खलु गच्छति स्वेः आनन्दरामायणतोऽधिकानि न सन्ति तीर्थानि हरेस्थलानि क्षेत्राणि धान्यानि पुण्यदानि तथा पुराणान्यथ कीर्तनानि आनन्दरामायणमेतदुत्तमं जप्यं पवित्रं श्रवणीयमादरात् यन्मङ्गलानामपि मङ्गलप्रदं स्मरानित्यं प्रणमामि सादरम्। एक श्लोकी आनंद रामायणम्। आदौ रावण मर्दनं द्विजगिरा तीर्थाटनं सीतया साकेते दशवाजिमेधकरणं पत्न्या विलासाटनं स्त्रीपुत्रग्रहणं स्नुखार्थमटनं पृथिव्याश्च संरक्षणम् रामार्चादिनिरूपणं दयतया स्वीयस्थलारोहणम् इति श्री एकश्लोके आनन्दरामायणं सम्पूर्णम्।